अथाष्टादशोऽध्यायः। श्रीशुक उवाच। तथा च भद्रश्रवा नाम धर्मसुतस्तत्कुलपतयः पुरुषा भद्राश्ववर्षे साक्षात् भगवतो वासुदेवस्य प्रियां तनुं धर्ममयीं हयशीर्षाभिधानां परमेण समाधिना सन्निधाप्येदमभिगृणन्त उपधावन्ति। भद्रश्रवस ऊचुः। ॐ नमो भगवते धर्मायात्मविशोधनाय नम इति। अहो विचित्रं भगवद्विचेष्टितं घ्नन्तं जनोऽयं हि मिषन्न पश्यति। ध्यायन्न सद्यर्हि विकर्म सेवितुं निर्हृत्य पुत्रं पितरं जिजीविषति। वदन्ति विश्वं कवयस्म नश्वरं पश्यन्ति चाध्यात्मविदो विपश्चितः। तथापि मुह्यन्ति तवाजमायया सुविस्मितं कृत्यमजं नतोऽस्मितम्। विश्वोद्भवस्थाननिरोधकर्मते ह्यकर्तुरङ्गीकृतमप्यपावृतः। युक्तं न चित्रं त्वयि कार्यकारणे सर्वात्मनि व्यतिरिक्ते च वस्तुतः। वेदान् युगान्ते तमसा तिरस्कृतान् रसातलाद्यो नृतुरङ्गविग्रहः। प्रत्याददे वै कवयेऽभियाचते तस्मै नमस्ते वितथे हिताय इति। हरिवर्षे चापि भगवान् नरहरिरूपेणास्ते तद्रूपग्रहणनिमित्तमुत्तरत्राभिधास्ये। तद्दयितं रूपं महापुरुषगुणभाजनो महाभागवतो दैत्यदानवकुलतीर्थीकरणशीलाचरितः प्रहरादो अव्यवधानानन्यभक्तियोगेन सह तद्वर्षपुरुषैरुपास्ते इदं च उदाहरति। ॐ नमो भगवते नरसिंहाय नमस्तेजस्तेजसे। आविराविर्भव वज्रनख वज्रदंष्ट्र कर्माशयान् रन्धय रन्धय तमो ग्रस ग्रस। ॐ स्वाहा अभयमभयमात्मनि भूयिष्ठा ॐ क्षरौं। स्वस्त्यस्तु विश्वस्य खलः प्रसीदतां ध्यायन्तु भूतानि शिवं मिथो धिया। मनश्च भद्रं भजता दधोक्षजे आवेश्यतां नो मतिरप्यहैतुकी। मागारदारात्मजवित्तबन्धुषु सङ्गो यदि स्याद् भगवत्प्रियेषु नः। यः प्राणवृत्त्या परितुष्ट आत्मवान् सिद्ध्यत्य दूरान्न तथेन्द्रियप्रियः। यत्सङ्गलब्धं निजवीर्यवैभवं तीर्थं मुहुः संस्पृशतां हि मानसम्। हरत्यजोऽन्तः श्रुतिभिर्गतोऽङ्गजं को वै न सेवेत मुकुन्दविक्रमम्। यस्यास्ति भक्तिर्भगवत्य किञ्चना सर्वैर्गुणैस्तत्र समासते सुराः। हरावभक्तस्य कुतो महद्गुणा मनोरथेनासति धावतो बहिः। हरिर्हि साक्षात् भगवान् शरीरिणामात्मा झषाणामिव तोयमीप्सितम्। हित्वा महास्तं यदि सज्जते गृहे तदा महत्वं वयसा दम्पतीनाम्। तस्माद्रजो रागविषादमन्युमानस्पृहा भयदैन्याधिमूलम्। हित्वा गृहं संसृतिचक्रवालं नृसिंहपादं भजता कुतो भयमिति। केतुमालेऽपि भगवान् कामदेवस्वरूपेण लक्ष्म्याः प्रियचिकीर्षया प्रजापतिर्दुहितॄणां पुत्राणां तद्वर्षपतीनां पुरुषायुषाहोरात्रपरिसङ्ख्यानानां यासां गर्भा महापुरुषमहास्त्रतेजसोद्वेजितमनसां विध्वस्ता व्यसवः संवत्सरान्ते विनिपतन्ति। अतीव सुललितगतिविलासविलसितरुचिरहासलेशावलोकलीलया किञ्चिदुत्तम्भित सुन्दरभ्रूमण्डलसुभगवदनारविन्दश्रिया रमां रमयन्निन्द्रियाणि रमयते। तद्भगवतो मायामयं रूपं परमसमाधियोगेन रमादेवी संवत्सरस्य रात्रिषु प्रजापतिर्दुहितृभिरुपेताःसु च तद्भर्तृभिरुपास्ते इदं च उदाहरति। ॐ ह्रां ह्रीं ह्रूं ॐ नमो भगवते हृषिकेशाय सर्वगुणविशेषैर्विलक्षितात्मने आकूतीनां चित्तीनां चेतसां विशेषाणां चाधिपतये षोडशकलाय छन्दोमयायान्नमयायामृतमयाय सर्वमयाय सहसे ओजसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात्। स्त्रियो व्रतैस्त्वा हृषिकेश्वरं स्वतो ह्याराध्य लोके पतिमाशासतेऽन्यम्। तासां न ते वै परिपान्त्यपत्यं प्रियं धनायुंषि यतो स्वतन्त्राः। स वै पतिः स्यादकुतो भयः स्वयं समन्ततः पाति भयातुरं जनम्। स एक एवेतरथा मिथो भयं नैवात्मलाभादधिमन्यते परम्। या तस्य ते पादसरोरुहार्हणं निकामयत्साखिलकामलम्पटा। तदेव रासीप्सितमीप्सितोर्चितो यद्भग्नयाच्या भगवन् प्रतप्यते।
मत्प्राप्तये जेषसुरासुरादयस्तप्यन्त उग्रं तप ऐन्द्रिये धियः ऋते भवत्पादपरायणान् न मां विन्दन्त्यहं त्वद्धृदया यतोजित सत्वं ममाप्यच्युतशीर्षिणि वन्दितं कराम्बुजं यत्त्वदधायि सात्वताम् बिभर्षि मां लक्ष्मवरेण्यमायया क ईश्वरस्येहितमूहितुं विभुरिति। रम्यके च भगवतः प्रियतमं मात्स्यम् अवताररूपं तद्वर्षपुरुषस्य मनोः प्राक् प्रदर्शितं स इदानीम् अपि महता भक्तियोगेन आराधयति इदं च उदाहरति। ॐ नमो भगवते मुख्यतमाय नमः सत्वाय प्राणाय औजसे सहसे बलाय महामत्स्याय नम इति। अन्तर्बहिश्चाखिललोकपालकैरदृष्टरूपो विचरस्युरुस्वनः स ईश्वरस्त्वं य इदं वशे नयन्नाम्ना यथा दारुमयीं नरस्त्रियं यं लोकपालाः किल मत्सरज्वरा हित्वा यतन्तोऽपि पृथक् समेत्य च पातुं न शेकुर्द्विपदश्चतुष्पदः सरीसृपं स्थाणु यदत्र दृश्यते। भवान् युगान्तार्णव उर्मिमालिनी क्षोणीमिमामोषधिवीरुधां निधिं मया सहोरुक्रमतेज ओजसा तस्मै जगत्प्राणगणात्मने नम इति। हिरण्मयेऽपि भगवान् निवसति कूर्मतनुं बिभ्राणस्तस्य तत्प्रियतमां तनुम् अर्यमा सह वर्षपुरुषैः पितृगणाधिपतिरुपधावति मन्त्रमिमं चानुजपति। ॐ नमो भगवते अकूपाराय सर्वसत्त्वगुणविशेषणायानुपलक्षितस्थानाय नमो वर्ष्मणे नमो भूम्ने नमो नमोऽवस्थानाय नमस्ते। यद्रूपमेतन्निजमाययार्पितमर्थस्वरूपं बहुरूपरूपितं सङ्ख्यानयस्यास्त्ययथोपलम्भनात् तस्मै नमस्ते व्यपदेशरूपिणे। जरायुजं स्वेदजमण्डजोद्भिदं चराचरं देवर्षिपितृभूतमैन्द्रियं द्यौखं क्षितिः शैलसरित्समुद्रद्वीपग्रहर्क्षेत्यभिधेय एकः यस्मिन्न सङ्ख्येय विशेषनाम रूपाकृतौ कविभिः कल्पितेयम् सङ्ख्यायया तत्त्वदृशापनीयते तस्मै नमः साङ्ख्यनिदर्शनायते इति। उत्तरेषु च कुरुषु भगवान् यज्ञपुरुषः कृतवराहरूप आस्ते तं तु देवी हैषा भूः सह कुरुभिरस्खलितभक्तियोगेन उपधावति इमां च परमामुपनिषदमावर्तयति। ॐ नमो भगवते मन्त्रतत्त्वलिङ्गाय यज्ञक्रतवे महाध्वरावयवाय महापुरुषाय नमः कर्मशुक्लाय त्रियुगाय नमस्ते। यस्य स्वरूपं कवयो विपश्चितो गुणेषु दारुष्विव जातवेदसं मथनन्ति मथना मनसादिदृक्षवो गूढं क्रियार्थैर्नम ईरितात्मने। द्रव्यक्रियाहेत्वयनेश कर्तृभिर्माया गुणैर्वस्तु निरीक्षितात्मने अन्वीक्षयाङ्गातिशयात्मबुद्धिभिर्निरस्तमायाकृतये नमो नमः। करोति विश्वस्थितिसंयमोदयं यस्येप्सितं नेप्सितमीक्षितुर्गुणैः माया यथा यो भ्रमते तदाश्रयं ग्रावणो नमस्ते गुणकर्मसाक्षिणे। प्रमथ्य दैत्यं प्रतिवारणं मृधे यो मां रसाया जगदादिसूकरः कृत्वाग्रदंष्ट्रे निरगादुदन्वतः क्रीडन्निवेभः प्रणतास्मितं विभुमिति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे भुवनकोशवर्णनं नामाष्टादशोऽध्यायः।